नेतुं विविधाः योजनाः सञ्चालयति। तासु योजनासु विशिष्टा योजना ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजना। तस्याः एव अंतर्गतानां सितंबर मासीय कक्षाणां माध्यमेन संस्कृते जीविकानाम् अवसराः इत्येतं विषयम् आधृत्य आयोज्यते प्रेरणासत्रमिदम्। सत्रेऽस्मिन् भवतीनां च हार्दिकं स्वागतम् अभिनन्दनम्। अद्य अस्माकं महत् सौभाग्यं वर्तते यत् संस्कृतस्य परम विदुष्यः अस्मन्मध्ये समागताः डॉक्टर दिव्या देशपांडेय महोदयाः। एताः महोदयाः शासकीय दूधाधारी श्री वैष्णव संस्कृत महाविद्यालय रायपुर छत्तीसगढ़े सहायक प्राध्यापिका पदं समलङ्कुर्वत्यः सन्ति। महोदयाः बहुभ्यः वर्षेभ्यः संस्कृतमातुः सेवायां संलग्नाः सन्ति। अत्र भवतीं सादरम् अभिनन्दनं वन्दनं वर्तते। कार्यक्रमस्य निर्विघ्न सफलतायै अस्माकं परंपरा अस्ति यत् सर्वप्रथमं मंगलाचरणं भवति। अतः मंगलाचरण प्रस्तोतुम् अहं सूरज अवस्थीम् आह्वयामि। सूरज अवस्थीम् आगत्य मंगलाचरणं कुर्यात्। आं महोदय, नमो नमः। सर्वेभ्यो नमो नमः। गणनाथ सरस्वतीं रविशुक्र बृहस्पतिं पंचेतान् संस्मरे नित्यं वेदवाणीं प्रवर्तये। अजास्य पीतवर्णस्य यजुर्वेदोक्षसूत्रधत् वामे पुलिसपाणिस्तु भूतिदो मङ्गलप्रदः। ज्ञानानन्दमयं दोषां निर्मलास्फटिकां कृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। वेदः शिवः शिवो वेदो वेदाध्यायी सदाशिवः। तस्मात् सर्वप्रयत्नेन वेदमेव सदा पठेत्। हरिः ॐ सादाशस्पातिमद्भूतं प्रियानिन्दरस्याकाम्यम् सनिं मेधामायासि दुग्गुशवाः जाम्मेधान् देवगणाः पीतरश्चोपासते तया मां धियमेधायाग्ने मेधावीनं पुरुषवाः। मेधां मे वरुणो ददातु मेधामग्निः प्रजापतिः मेधामिन्द्रश्च वायुश्च मेधान् ददातु मे स्वाहा। इदं मे ब्रह्मा च क्षत्रं चोभे श्रियामश्नुताम् मयि देवा ददातु श्रियां तस्मै ते स्वाहा। हरिः ॐ नमो नमः। धन्यवादाः। जय जय हे भगवती सुरभारती तव चरणों प्रणमामः। इतः परं मातुः सरस्वत्याः वन्दनायै आराध्याम् आह्वयामि। आगत्य सरस्वती वन्दनां प्रस्तौतु आराध्य। या कुन्देन्दु तुषारहार धवला या शुभ्रवस्त्रावृता या वीणाम्बरदण्ड मण्डितकरा या श्वेतपद्मासना या ब्रह्माञ्चित शङ्कर प्रभृतावि देवैः सदा वन्दिता
क्षमां पातु सरस्वती भगवती नियसिसिजाड्यां पहा शुक्लाम्बरं विचारसार्यपरमा माद्यां जगद्व्यापिनी वीणां पुस्तकधारिणीं भयदा जाड्यान्तिकारापहा हस्ति स्फाटिकमालिकां दधैति पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवती बुद्धिं प्रदां शारदां बुद्धिं प्रदां शारदां। सर्वेभ्यो नमो नमः। धन्यवाद। मातुः शारदां वदनां कर्तुं सादरं धन्यवादाः। संस्थानस्य गाथां गातुम् इदानीं संस्थानगीतिकायै सायिताम् आह्वयामि। कृपया संस्थानगीतिकां गायतु सायिता। गुरुजी, सर्वेभ्यो नमो नमः। मम गुरुजनः कृपया मह्यम् आशीषं ददातु। श्रुति सामेर भार विचार हारं ग्राहयत् प्रतिपलमलं जनमोहिनीं संवर्धयत् कविकुलं ऋषिमुनिमा पुरुषाय भूषित संस्कृतं जनया श्रुतं संस्थानमीता जयतु भुवि उत्तरप्रदेश जमातुतं वसुधादिकविकमनीय रचना सारकं गुणिमन्दिरं भवभूति पंचम वेद भारत भावन चंदिरम कवि कालिदास कला कलापम दर्शयत् कवि संश्रितं संस्थानमीता जयतु भुवि उत्तर प्रदेश जमातुतं प्राकृत कवि विकासकं मृदुपालि काव्यविभावकं पुरुषार्थपद्यसंश्लेषकं प्रादेशिकं गुरुदर्शकं भाषाप्रसारणधर्मलीनं लौकिकं बुद्धिभावितं संस्थानमीता जयतु भुवि उत्तर योग प्रयो पुरोहितादिसुराश्च वैभवरक्षकं निद्रानिमीलित चक्षुषं ऋतुमेव नेत्रविमोचकं साहित्यदर्शन मूलभीतिनवीन कविगुणशोधकं संस्थानमीत जयतु भुवि उत्तर प्रदेश जमातुतं संस्थानमीत जयतु भुवि उत्तर प्रदेश जमातुतं। नमो नमः गुरुजी। सर्वेभ्यो नमो नमः। शुभ संध्या च। धन्यवादाः। समागतानाम् अतिथीनां परिचयार्थम् अहं संस्थानस्य शिक्षिकाम् आस्था महोदयाम् आह्वयामि। कृपया आगत्य समागतानाम् अतिथीनां परिचयं कारयतु। हरि ओम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते।
नमस्कारः सर्वेभ्यः। उत्तरप्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वया संचालितानां प्रथम द्वितीय स्तर संस्कृत भाषा शिक्षण कक्षाणां परतया संस्कृते जीविकानाम् अवसराः इत्येतं विषयम् आधृत्य प्रेरणासत्रं समाचर्यते। तस्य अन्तर्गते आयोजिते सत्रेऽस्मिन् अस्माकं महता सौभाग्येन मुख्यवक्तृरूपेण संस्कृतसमाराधिका डॉक्टर दिव्या देशपाण्डे महोदयाः समागताः सन्ति। एताः महोदयाः रायपुरस्थ शासकीय दूधाधारी श्री वैष्णव संस्कृत महाविद्यालयस्य सहायिकाचार्याः वर्तन्ते। एताः महोदयाः 22 वर्षेभ्यः संस्कृतभारत्याः कार्यकर्त्र्यः वर्तन्ते, अथ च सम्प्रति प्रान्तबालकेन्द्रप्रमुखाः अपि सन्ति। एतासां महोदयानाम् अन्तर्गते सम्प्रति 3 शोधच्छात्राः शोधकार्यं कुर्वन्तः सन्ति। इतोपि एताः महाभागाः एकस्मिन् विश्वविद्यालये अकादमिक परिषत् सदस्याः अपि सन्ति। एतासां महोदयानां पाठेयं वयम् अद्य प्राप्स्यामः। अस्तु, धन्यवादः, नमस्कारः। धन्यवादाः। प्रणतिभावैर्याहरामः। समागतानां स्वागतं कर्तुं स्वागतगीताय गंगोत्री शुक्लाम् आह्वयामि। कृपया स्वागतगीतं प्रस्तौतु गंगोत्री शुक्लाम्। नमो नमः महोदय, सर्वेभ्यो नमो नमः। अहं नगरे निवसामि। अहं स्वागतगीतं महामहनीय मेधावी गातुम् इच्छामि। नमो नमः महोदय। मेधावी तदीयं स्वागतं मेधाविं त्वदीयं स्वागतं कुर्मः। गुरोर्गीर्वाणे भाषायां त्वदीयं स्वागतं कुर्मः। दिनं नो धन्यतं मेतत् इयं मङ्गलमयी बेला। दिनं नो धन्यतं मेतत् इयं मङ्गलमयी बेला। वयं बालकायेते त्वदीयं स्वागतं कुर्मः। महामहनीयमेधाविं त्वदीयं स्वागतं कुर्मः। न काचित् भावना भक्ति न काचित् साधना शक्ति। न काचित् भावना भक्ति न काचित् साधना शक्ति। परं नो सुमन श्रद्धाशु माञ्जलिभिः त्वदीयं स्वागतं कुर्मः। महामहनीयमेधाविं त्वदीयं स्वागतं कुर्मः। किमधिकं ब्रूमहे श्रीमन् किमधिकं ब्रूमहे श्रीमन् निवेदन मेतदैवैकं। किमधिकं ब्रूमहे श्रीमन् निवेदन देवतैवैकं। बाला अविस्मृतिं नेया नो बाला विस्मृतिं नेया त्वदीयं स्वागतं कुर्मः। महामहनीयमेधाविं
त्वदीयं स्वागतं कुर्मः न धूपं दीपनैवेद्यं न किञ्चित् भक्तिसाहित्यं न धूपं दीपनैवेद्यं न किञ्चित् भक्तिसाहित्यं न पुष्पं चन्दनं श्रीमन् न पुष्पं चन्दनं श्रीमन् त्वदीयं स्वागतं कुर्मः महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः। तो धन्यवाद महोदय। नमो नमः। सर्वेभ्यो नमो। जी धन्यवादः भगिन्यै। प्रास्ताविकं स्वागतभाषणाय अस्माकं मध्ये अस्माकं समन्वयक महोदयाः श्रीमन्तः दिव्यरञ्जन महोदयाः सन्ति। अहं महोदयं प्रार्थयामि कृपया स्वागतभाषणं करोतु इति। वंदे संस्कृतमातरम्। महोदयं हर्षस्य विषयः उत्तर प्रदेश संस्कृत संस्थानेन आयोज्यमानायाः संस्कृत शिक्षण कक्षायाः अंतर्गतं प्रेरणासत्रमिदं समायोज्यते। तत्र मुख्य विषयः संस्कृते जीविकानाम् अवसराः। अस्मिन् सत्रे यत् अद्य प्रेरिकात्वेन उपस्थिताः याः वर्तन्ते डॉक्टर दिव्या देशपांडे वर्याः, सर्वादौ अहं तासाम् उत्तर प्रदेश संस्कृत संस्थान पक्षतः हार्दं स्वागतं व्याहरामि। अथ च अस्माकं मार्गदर्शकाः अस्मन् निदेशकाः तेषामपि अस्मिन् सत्रे हार्दं स्वागतं व्याहरामि। तथा ये सर्वदा अस्माकं सहायतां कुर्वन्ति, अस्मान् मार्गं प्रदर्शयन्ति, तेषां समेषामपि मान्यानां संस्थानस्य अधिकारिणां, प्रशिक्षण प्रमुखानां, प्रशिक्षण समन्वयकानां, अहर्निशं ये संस्कृतमातुः सेवायां रताः सन्ति, समेषामपि सम्मानीयानाम् अस्माकं प्रशिक्षकाणाम्, अथ च सरस्वती साधु तत्पराणां समेषां प्रशिक्षुणां संस्थानपक्षतः हार्दं स्वागतं व्याहरामि। यद्यपि भवन्तः समेपि संस्थानेन सुपरिचिताः, पुनरपि किञ्चित् वृत्तम् अत्र ब्रवीमि। तत्र संस्थानमाध्यमेन बहवः कार्यक्रमाः, बह्व्यः योजनाः आवर्षं प्रचलन्त्यः सन्ति। तासु योजनासु एका इयम् ऑनलाइन माध्यमेन संस्कृत शिक्षणं योजना वर्तते, यया न केवलं भारतस्य छात्राः अपितु विदेशेभ्यः अपि जनाः पठन्तः सन्ति। अनया योजनया प्रायः प्रतिमासं प्रातः 8 वादनात् आरभ्य रात्रौ 9 वादनपर्यन्तं 30-40 कक्षाः प्रचलन्ति। तत्र स्तरद्वयं, प्रथमस्तरीया कक्षा, द्वितीयस्तरीया कक्षा च। प्रायः अहं मन्ये प्रतिमासं 2000 यावन्तः छात्राः अनया योजनया लाभान्विताः भवन्ति, संस्कृतं पठन्ति।
तथैव प्रदेशव्यापिनी योजना वर्तते गृहे गृहे संस्कृतम्। योजनायाः लक्ष्यस्य ज्ञानं भवति। प्रतिगृहं संस्कृतं भवतु इति धिया एषा योजना वर्तते। सम्पूर्णेऽपि उत्तरप्रदेशे इयं योजना प्रचलति। प्रतिमासं 12 दिवसात्मिका कक्षा, तत्रापि प्रायः 50-60 कक्षाः प्रचलन्ति। प्राय 1500-2000 यावन्तः छात्राः तत्रापि संस्कृतं पठन्तः सन्ति। तथैव ऑफलाइन माध्यमेन एव योगकक्षाः, ज्योतिषकक्षाः, पौरोहित्यकक्षाः, अन्ये ये छात्राः संस्कृतविषयम् आधृत्य यूपीएससी परीक्षामपि लिखितुम् इच्छन्ति, तेषां कृते अपि कक्षायाः कल्पना वर्तते, कक्षाः प्रचलन्ति। प्रामुख्यं सर्वाः अपि योजनाः, सर्वाः अपि कक्षाः निःशुल्कमेव। एताः योजनाः अतिरिच्य संस्कृतसम्मेलनानि, विद्वत्सङ्गोष्ठयः, विदुषां सम्माननकार्यक्रमः, छात्राणां प्रोत्साहनाय प्रतियोगिताः, एतादृशाः बहवः कार्यक्रमाः, पुस्तकानां पत्रपत्रिकाणां प्रकाशनं संस्थानमाध्यमेन जायमानाः सन्ति। एतादृशाः कार्यक्रमाः तत्र भवन्तः समेपि सहायकाः एव, भवत्सु एव समेपि भागं गृह्णन्तः सन्ति। अत्र प्रामुख्यमस्ति एतं विषयम् अवलम्ब्य प्रेरणासत्रं किमर्थम्? यतोहि वयं समेपि संस्कृतं पठन्तः स्मः, परं पुनरपि बहुधा प्रश्नोऽयं समुदेति यत् संस्कृतं किमर्थं? संस्कृतं पठित्वा अस्माकं भविष्यं किं? संस्कृतस्य कुत्र उपयोगः? कः मार्गः? एतादृशाः बहवः प्रश्नाः बहुवारं मनसि आयान्ति। तेषां समेषामपि प्रश्नानां निराकरणाय अथ च संस्कृतम् आश्रित्य जीविकायै वयं समेपि प्रयत्नं कुर्मः, सफलतां च प्राप्नुमः इति धिया एतत् सत्रम् एतं विषयम् अवलम्ब्य समायोजितं वर्तते। तत्र अस्माकं सत्रे अद्यतन मुख्या प्रेरिकाः सन्ति। ताः अस्मान् बोधयिष्यन्ति, मार्गं प्रदर्शयिष्यन्ति। नाधिकं वच्मि, पुनरेकवारं भवतां समेषां संस्थानपक्षतः स्वागतं व्याहरन् शुभकामनाः च प्रयच्छन् स्वां गिरां विरमामि। धन्यवादः। कोटिशः धन्यवादः महोदयेभ्यः। इदानीं कक्षागत अनुभवं श्रावयितुम् अहं राहुल महोदयम् आह्वयामि। कृपया आगत्य स्वकक्षागत अनुभवं श्रावयति। गुरुजी, नमो नमः सर्वेभ्यः सम्मानितजनेभ्यः मम अभिवादनं स्वागतं च। मम नाम राहुल तिवारी अस्ति। अहम् एकः अभियन्ता अस्मि। अहम् IIT मुम्बईतः अभियान्त्रिकी उपाधिं प्राप्तवान्। इदानीम् अहं सेल् इति नाम्नः सार्वजनिक क्षेत्रस्य इस्पात् संस्थाने महाप्रबन्धकरूपेण कार्यं करोमि। अद्य अहं स्वस्य पाठ्यक्रमस्य अनुभवं वर्णयिष्यामि। अहम् अस्मिन् पाठ्यक्रमे अध्ययनं कृत्वा बहुविधं ज्ञानं कौशलं च प्राप्तवान्। अयं पाठ्यक्रमः केवलं सैद्धान्तिकज्ञानं न ददाति स्म, अपि तु व्यावहारिकं दृष्टिकोणं च प्रदत्तवान्। अयं पाठ्यक्रमः सुव्यवस्थितः अस्ति, यत्र सैद्धान्तिकं तथा व्यावहारिकं ज्ञानं सम्यक् समाहितम्। शिक्षकाः अत्र अतीव ज्ञानिनः, सहकारिणः, धैर्यिणः, प्रेरकाः, विद्वांसः च सन्ति, यैः ज्ञानं सहजं स्पष्टं च प्रदत्तम्। शिक्षकानां मार्गदर्शनं मम समग्र विकासाय सहायकं जातम्। अनेन पाठ्यक्रमेण अहम् अनेकानि नवीनानि
ज्ञानानि कौशलानि च प्राप्तवान्। एतेषां कौशलानां प्रयोगः मया कार्यक्षेत्रे सफलतायाः मार्गदर्शकः भविष्यति। अस्मिन् पाठ्यक्रमे अध्ययनं कृत्वा मम आत्मविश्वासः अपि वर्धितः। अद्य अहं न केवलं नूतनं ज्ञानं प्राप्तवान्, अपि तु आत्मविश्वासेन कार्याणि सम्पादयितुं समर्थः अस्मि। मम समस्या परिष्कार कौशलम् आत्मनिर्भरता च वर्धिता। अस्मिन् पाठ्यक्रमे अध्ययनं कृत्वा मम जीवनदृष्टिः परिवर्तिता अपि। अन्ते अहं वदामि यत् अस्मिन् पाठ्यक्रमे मया यत् ज्ञानं प्राप्तं तत् मम जीवनस्य उन्नतये सहायकं भविष्यति। अयं पाठ्यक्रमः केवलं पाठ्यज्ञानं न दत्तवान्, अपि तु आत्मविश्वासं, समस्या समाधान कौशलं तथा नवाविचारचिन्तनं च वर्धितवान्। आयोजकानां, शिक्षकेभ्यः च अहं हार्दं धन्यवादं ज्ञापयामि। तेषां मार्गदर्शनं मम जीवनयात्रायाः विकासाय महत्वपूर्ण भविष्यति। अहम् उत्तरप्रदेश सर्वकारस्य उत्तरप्रदेशस्य संस्कृतसंस्थानस्य च आभारी अस्मि यत् अस्मभ्यं निःशुल्कं संस्कृतं शिक्षितुम् एतादृशं सुन्दरं मञ्चं प्रदत्तवन्तः। धन्यवादः। नमो नमः। बहु शोभनं। बहु उत्तमरीत्या महोदयः कक्षागत अनुभवं श्रावितवान्। धन्यवादाः महोदयाय। इतः परम् एकं संस्कृतगीतं गातुम् अस्माकं मध्ये आगच्छति माण्डवी मिश्रा भगिनी। एकं संस्कृतगीतं माण्डवी भगिनी। सर्वेभ्यो नमो नमः। वन्दे सदा स्वदेशम् एतादृशं स्वदेशं वन्दे सदा स्वदेशम् एतादृशं स्वदेशं गङ्गा पुनाति बालं रीवाकटिप्रदेशं वन्दे सदा स्वदेशम् एतादृशं स्वदेशम् काशी प्रयाग मथुरा बृन्दाटवी विशाला द्वारावती सुकाञ्ची विदिशार्द तीर्थमाला सम्भूषयन्ति कामं यस्या प्रशान्तदेशं वन्दे सदा स्वदेशम् एतादृशं स्वदेशम् सलिलं सुधा मधुरितं पवनोपगन्धवाही चरितं विकल्पकलितं धर्मोदयावगाही यत् प्राङ्गणं सवलितं कौतूहलैर्विशेषम् गंगा पुनाति भालं वन्दे सदा स्वदेशम् वन्दे सदा स्वदेशम् एतादृशं स्वदेशं गंगा पुनाति भालं रीवाकटी प्रदेशम् गायन्ति यस्य देवा शुभगीतिकानि नित्यं सर्वे भवन्तु सुखिनो यस्यैव देवकृत्यम् अभयप्रदोषदेव दिशा समयन्ति पापुलेशं गङ्गा पुनाति भालं रीवाकटी प्रदेशम् वन्दे सदा स्वदेशम् एतादृशं स्वदेशं गंगा पुनाति भालं रीवाकटी प्रदेशम्। जयतु संस्कृतं, जयतु भारत। सुन्दरं, बहु शोभनं। धन्यवादाः भगिनी। एतदनन्तरं पुनः एकं कक्षागत अनुभवं शृणुमः। अनुभवं श्रावयति रश्मि कुहली महोदया स्वकीयां कक्षागत अनुभवम्। नमो नमो सर्वेभ्यः।
मम नाम रश्मि अस्ति। अहं संस्कृते जीविकानाम् अवसरः इत्यस्मिन् विषये स्व अनुभवं वदिष्यामि। संस्कृतस्य अध्ययनेन व्यक्तित्वविकासः बौद्धिक विकासः भवति, एकाग्रतायाः वृद्धिः भवति। संस्कृतं ज्ञानं सांस्कृतिकसंस्कारम् अपि ददाति। संस्कृतस्य अध्ययनेन स्वपवित्रपुस्तकानि पठितुं शक्नुवन्ति। एतस्य अध्ययनं ज्ञानं वर्धयति, मन्त्रं जापे अपि त्रुटिः न भवति। एतस्य ज्ञानेन ग्रन्थानाम् अनुवादकार्ये, शैक्षणिकक्षेत्रे, सांस्कृतिकसंरक्षणे, व्यवसाये, शोधक्षेत्रे, विश्वविद्यालयेषु च विविधरोजगारस्य अवसराः सन्ति, येन वयं सम्यक् जीविका अर्जितुं शक्नुमः। धन्यवादः। धन्यवादः भगिन्यै। अधुना सः समयः आगतः यस्य प्रतीक्षाम् औत्सुक्येन वयं कुर्वन्तः स्म। अद्य अस्माकं सौभाग्यं वर्तते, संस्कृतस्य परं विदुषः अस्मन् मध्ये समागताः सन्ति डॉक्टर दिव्यादेशपाण्डे महोदयाः। एताः महोदयाः शासकीय दूधाधारी श्री वैष्णव संस्कृत महाविद्यालय रायपुर छत्तीसगढ़ सहायक प्राध्यापिका पदं समलङ्कृत्य सन्ति। देववाणी समाराधिका डॉक्टर दिव्यादेशपाण्डे महोदयाः सादरं विनिवेदयामि यत् स्ववचोभिः अस्मान् अभिषिञ्चन्तु इति। महोदय। हरि ओम, मम ध्वनिः आयाति वा? आं श्रूयते श्रूयते। इदानीम् आयाति भगिनि महोदय। सरस्वती महाभागे विद्ये कमललोचने विद्यारूपे विशालाक्षी विद्यां देहि नमोऽस्तुते। नमः सभायै। अत्र उपस्थिताः उत्तरप्रदेश संस्कृत संस्थानस्य अधिकारिणः, सर्वे माननीयाः प्रशिक्षकाः तथा च सर्वे ये संस्कृतं ज्ञातुम् इच्छन्ति, ये संस्कृतज्ञाः सन्ति वा ये संस्कृतानुरागिणः रागिणः सन्ति, अहं सर्वेभ्यः इदानीं अहं सर्वान् अहं प्रणमामि। अहम् एकं गीतम् इदानीं श्रुतवती, वन्दे सदा स्वदेशम्। वयं सर्वे सौभाग्यशालिनः स्मः यत् भारत अस्माकं देशः वर्तते। वयं सर्वे भारतस्य निवासिनः सन्ति। गायन्ति देवा किल गीतकानि धन्यास्तुते भारत भूमिभागे स्वर्गापवर्गास्पदमार्गभूते भवन्ति भूयः पुरुषो स्वरस्तात्। अर्थात यत्र यस्य स्तुतिः देवाः अपि कुर्वन्ति तथा अस्माकं देशः वर्तते। देशः उत राष्ट्र नाम किम्? केवलं भूभागः इति राष्ट्रं न भवति। केवलं ये अत्र निवासिनः सन्ति ते एव राष्ट्रं न भवति, अपितु राष्ट्रस्य एका संस्कृति वर्तते। सा संस्कृति एव राष्ट्रजीवनस्य कृते आवश्यकी। यदा आङ्ग्लीयजनाः अत्र आगतवन्तः तदा ते अत्र दृष्टवन्तः यत् अत्रत्यः ये जनाः सन्ति तेषां इतः पूर्वमपि एकः इतिहासः आसीत् यत्र अनेके आक्रमणकारिणः आगतवन्तः तथापि तेषां स्थितिः दुर्बला न जाता। अनन्तरं तेषां मनसि इच्छा आसीत् कि एते कथं
इदानीं पर्यन्तं स्वस्य संस्कृतिं रक्षणं कृतवन्तः इति। एकः मैकाले महोदयः आसीत्, सः स्वस्य रिपोर्ट् दत्तवान्। सः उक्तवान् यत् अत्रत्यः या संस्कृतिः अस्ति, सा संस्कृति एव एतेषां रक्षणम्, एतस्य देशस्य रक्षणं करोति। इदानीं संस्कृतिः नाम किम्? संस्कृतिः नाम स्वभाषा, संस्कृतिः नाम स्वभूषा, संस्कृतिः नाम स्वदेशः, संस्कृति नाम स्वभावः। तदा ते ज्ञातवन्तः कि इदानीं संस्कृतेः ह्रासं यदि भविष्यति चेत् निश्चयेन एतस्य देशस्य अधीनता अपि वयं प्राप्तुं शक्नुमः इति। यतोहि एते सर्वे तु स्वस्य स्वाधीनतायाः कृते कृतसङ्कल्पाः सन्ति। अतः प्रप्रथमं ते अस्माकं या शिक्षणपद्धतिः अस्ति, सा शिक्षणपद्धतिः कथं नष्टा भवेत् एतस्य कृते प्रयत्नं कृतवन्तः। ते ज्ञातवन्तः अत्र गुरुकुलपरम्परा अस्ति, एका भाषा अस्ति, सा भाषा संस्कृतं। तस्यां भाषायाम् अनेके ग्रन्थाः सन्ति, येषु ग्रन्थेषु सम्पूर्ण ब्रह्माण्डस्य ज्ञानं निहितं वर्तते। अतः प्रप्रथमं ते नैरेटिव विमर्शः ते सर्वे सेट् कृतवन्तः। तो विमर्शः किमासीत्? संस्कृतं कठिनं, संस्कृतं पण्डितानां भाषा, संस्कृतं कर्मकाण्डस्य भाषा। सम्पूर्ण समाजे तदैव नैरेटिव, सः एव विमर्शः इदानीमपि स्थापितम् अस्ति। अतः वयं चिन्तनमेव न कर्तुं शक्नुमः यत् पठित्वा वयम् आधुनिकं भवितुं शक्नुमः इति। संस्कृतं पठित्वा वयम् आजीविकानाम् अवसराः प्राप्तुं शक्नुमः इति। सत्यमस्ति, प्रयोजनेन विना न कार्यं सिद्ध्यति। यदि प्रयोजनस्य सिद्धिः भवति चेत् कार्यस्य प्रति जागृतिः अपि स्वयमेव आगच्छति। तो प्रयोजनं किम्? प्रयोजनं यत् वयं संस्कृत भाषा पठित्वा किमपि प्राप्तुं शक्नुमः न वा? एका भगिनी उक्तवती, संस्कृतं पठित्वा वयं ज्ञानं प्राप्तुं शक्नुमः, किन्तु एषा भाषा केवला धर्मकरी भाषा न, एषा भाषा अर्थकरी भाषा अपि अस्ति। धर्म अर्थ काम मोक्ष चतुर्णां पुरुषार्थानां प्राप्तिः वयं संस्कृतं पठित्वा कर्तुं शक्नुमः। चेत एषा भाषा यदि अर्थकरी भाषा अस्ति, तो वयं कथं धनार्जन कर्तुं शक्नुमः इति ज्ञानम् अत्यावश्यकम् आधुनिक युगे। यदि वयं ज्ञानं न प्राप्नुमः चेत् यथा अनेकेषु प्रान्तेषु भवति यत् व्यावसायिक शिक्षायाः स्थाने इदानीं प्राचार्याः वदन्ति कि अरे संस्कृत पढ़कर क्या करना है, ऐसा करो संस्कृत छोड़ दो और व्यावसायिक शिक्षा ले लो। अनेकेषु प्रान्तेषु तथा भवति। इदानीं ते सर्वे शिक्षकाः इदानीं चिन्तिताः सन्ति। ये कदापि संस्कृतस्य विषये चिन्तनमपि न कृतवन्तः, ते अपि इदानीं चिन्तनं कुर्वन्ति यत् संस्कृतस्य रक्षणं कथं करणीयं, यतोहि इदानीं तेषाम् आजीविकायाः रक्षणम् आवश्यकम्। अतः मित्राणि, संस्कृते कुत्र कुत्र आजीविकानाम् अवसराः सन्ति इति यदि वयं जानीमः, तस्य प्रचारं कुर्मः, तस्मिन् विषये समाजे वयं जागृतिम् आनयामः, तदा निश्चयेन संस्कृतं प्रति जनानां रुचिवर्धनं भविष्यति। अतः अहम् अत्र आस्था भगिनी पीपीटी इदानीं शेयर न भवति वा? करोमि वा? भवत्याः नाम? आम् भगिनी, कृपया। तो इदानीं
वयं सर्वे वदामः संस्कृतं प्राचीना भाषा, संस्कृतं वैज्ञानिकी भाषा, संस्कृतं अस्माकं आधुनिकी अस्माकं वेदानां भाषा, अस्माकं शास्त्राणां भाषा। किन्तु इदानीं संस्कृतम् आधुनिकी भाषा इति अपि वक्तव्या। संस्कृतं पठ आधुनिको भव। तु अस्मिन् युगे यतोहि युगानुसारेण यदि वयं परिवर्तनं न कुर्मः, यदि युगानुसारेण वयं संस्कृतस्य आधुनिकतायाः वर्धनं न कुर्मः चेत् निश्चयेन संस्कृतस्य कृते समस्या भविष्यति। इदानीम् अहं निराशिता नास्मि, यतोहि अनुकूलतायाः समयः एषः वर्तते। किन्तु तथापि अस्मिन् एव समये, अस्मिन् एव युगे संस्कृतस्य विषये जनजागृतिः आवश्यकं वर्तते। अतः एषः विषयः सम्यक् विषयः अस्ति। तथा च ये विषयस्य चयनं कृतवन्तः तान् अहं साधुवादं ददामि। इदानीं संस्कृतस्य आस्था भगिनी किञ्चित् अग्रे। संस्कृते आजीविकानाम् अवसराः कुत्र कुत्र सन्ति इति वयम् इतोपि अग्रे सर्वत्र पठितुं शक्नुमः। तस्मिन् विषये वयं गूगल माध्यमेन अपि ज्ञातुं शक्नुमः। यदा आस्था भगिनी उक्तवती कि अस्मिन् विषये वक्तव्यं, तदा अहम् उक्तवती कि भगिनी अहम् उदाहरणानि दत्त्वा वक्तुमिच्छामि, यतोहि तत्र तस्य केवलं व्यावहारिक सैद्धान्तिकं न अपितु सैद्धान्तिकः न अपितु व्यावहारिकः पक्षः किम् अस्ति एतत् अपि ज्ञातव्यम्। तो यदा वयम् आजीविकानाम् अवसराणां विषये चिन्तनं कुर्मः तदा तत्र पक्षद्वयं वर्तते। सर्वत्र यत्र कुत्रापि आजीविकानां विषये वयं चिन्तयामः तत्र पक्षद्वयं वर्तते। उद्यमिता तथा च शासकीय अशासकीय ये संस्थाः सन्ति तत्र कुत्र कुत्र आजीविकायाः अवसराः सन्ति इति। सर्वप्रथम अहम् उद्यमिता विषये वक्तुम् इच्छामि। सर्वे जानन्ति संस्कृतं पठित्वा अर्थात संस्कृत प्राच्य विधिना पठित्वा पौरोहित्य कार्यं वयं कर्तुं शक्नुमः। सर्वे जानन्ति एव। कर्मकाण्डस्य विषये अनेके पाठ्यक्रमाः सर्वेषु इदानीं तु महाविद्यालयेषु अपि सर्टिफिकेट कोर्सेस् तत्र चलन्ति। सर्वेषु विश्वविद्यालयेषु अपि तत्र पौरोहित्य पाठ्यक्रमाः तत्र चलन्ति। एकस्मिन् दिवसे एकस्मिन् विद्यालयस्य कृते एकं विज्ञापनम् अहं प्राप्तवती। मम महाविद्यालये एकः वेदविभागस्य प्राध्यापकम् अहं प्रेषितवती। उक्तवती महोदयः इदानीं छात्राणां कृते प्रेषयतु। तत्र 15,000 रूप्यकाणि लिखितम् आसीत् यत् यदि एते वेदानां पारायणं करिष्यन्ति चेत् 15,000 ते ददति इति। तत्र प्राध्यापकः लिखितवान्। अहम् उक्तवती महोदय कुछ नहीं से तो कुछ अच्छा है, भवान् प्रेषयतु इति। प्राध्यापकः उक्तवान् महोदय एकस्य वेदस्य पारायणस्य कृते 30,000 एकस्मिन् समये केवलं प्रातः काले इदानीं प्राप्तुं शक्नुवन्ति जनाः। भवन्तः चिन्तयन्तु इदानीम् अपि ये काशीं मम महाविद्यालयतः रायपुरतः बालकाः काशीं गत्वा तत्र पौरोहित्य कार्यं कुर्वन्ति। वदन्ति महोदय एकस्मिन् मासे अहं 65,000 रूप्यकाणि प्राप्स्यामि इति। अतः ते इदानीं तत्र गत्वा कार्यं कुर्वन्ति। वयं गृहे भूत्वा पौरोहित्य इत्यस्य अभ्यासं कृत्वा सहस्राणि रूप्यकाणि प्राप्तुं शक्नुमः। तथापि वयं वदामः यत् संस्कृते किमपि नास्ति। एकः
एस्ट्रोटॉक नामकम् ऐप् अहं दृष्टवती। तस्य ऐप् इत्यस्य ज्योतिष इत्यस्य ऐप् वर्तते एस्ट्रोटॉक इति। एस्ट्रो इत्युक्ते ज्योतिष। तत्रत्यः एकः फाउंडर अस्ति। फाउंडर इत्युक्ते यः स्थापना एस्ट्रोटॉक इत्यस्य कंपनी इत्यस्य स्थापनां सः कृतवान्। तस्य नाम अस्ति पुनीत गुप्ता। सः एकस्मिन् मल्टीनेशनल कंपनी MNC मध्ये कार्यरतः आसीत्। यथा राहुल जी इदानीं अभियान्त्रिकी पठित्वा तत्र कार्यं करोति तथैव तस्य कापि समस्या आसीत्। सः ज्योतिषाचार्यस्य समीपे गतवान्, उक्तवान् महोदयः एषा समस्या वर्तते। ज्योतिषाचार्यः उक्तवान् अस्तु चिन्ता नास्ति, वर्षद्वयस्य प्रश्नः अस्ति, भवान् इदानीं किं करोतु कि भवान् इदानीं अहं यथा वदामि भवान् तथा करोतु, वर्षद्वयस्य अनन्तरं सर्वं सम्यक् भविष्यति। सः तथैव कृतवान्। वर्षद्वयं पर्यन्तं यत्किमपि ज्योतिषाचार्यः उक्तवान् तथैव अभवत्। वर्षद्वयस्य अनन्तरं सः स्वस्य आजीविकां मल्टीनेशनल कंपनी इत्यस्य त्यक्त्वा स्वस्य एस्ट्रोटॉक इति कंपनी स्वस्य उद्घाटनं कृत्वा इदानीं अरब खरब मिलियन तस्य इदानीं धनार्जनं भवति। अहं ह्यः एव एकस्मिन् कार्यक्रमे आसम्, तत्र एका ज्योतिषाचार्या अपि आगतवती। अहम् इदानीं कथा न श्रावयामि, सत्यं वदामि। सा 60 वर्षीया सामान्य महिला आसीत्। सा उक्तवती इदानीम् अहम् एस्ट्रोटॉक मध्ये अस्मि, 22 रूप्यकाणि प्रतिनिमेषस्य कृते प्राप्नोमि, 11 रूप्यकाणि स्वयमेव स्वीकरोमि, 11 रूप्यकाणि कंपनी स्वीकरोति। अहं गृहे भूत्वा सहस्रशः रूप्यकाणि इदानीं प्राप्नोमि, किमपि न करणीयम्। अहम् उक्तवती भवती सर्वं जानाति वा, अर्थात् भवती तद् टेक्नोलॉजी फ्रेंडली अस्ति वा? सा उक्तवती कि न भगिनी, अहं तु किमपि न जानामि, किन्तु तत्र कथं करणीयम् इति जानामि। मम 15 ये परिचिताः सन्ति ते अपि ज्योतिषाचार्याः तत्र सन्ति, ते अपि धनम् इदानीं प्राप्नुवन्ति। इदानीं भवन्तः चिन्तयन्तु कि केवलं गृहे भूत्वा एका गृहिणी संस्कृतं पठित्वा ज्योतिषं पठित्वा कार्यं कर्तुं शक्नोति। वयं वदामः संस्कृते अवसराः एव न सन्ति। सर्वत्र यत्र कुत्रापि भवन निर्माणं भवति, इदानीं तु बिल्डर्स भवन निर्माणं कुर्वन्ति। सर्वे इदानीं लिखन्ति तत्र कि वास्तु के हिसाब से ये जो भवन है ये परफेक्ट है। ये वास्तुविदः सन्ति, तेषाम् इदानीम् आधुनिक अस्ति इंटीरियर डेकोरेटर्स। ते इदानीं वदन्ति कथं किं करणीयं, तथाविध वयं कुर्मः। ते इंटीरियर डेकोरेटर्स ये अस्माकं वास्तुविदः एव सन्ति, ते इदानीं सहस्रशः रूप्यकाणि केवलम् उद्यमिता माध्यमेन प्राप्नुवन्ति। एका कथावाचिका अहं पठितवती, 9 लक्ष रूप्यकाणि स्वीकृत्य कथावाचनं करोति। अनेके कथावाचकाः सन्ति ये सहस्रशः केवलं स्वस्य ज्ञानस्य वर्धनं, केवलं स्वस्य अभ्यासस्य वर्धनं कृत्वा इदानीं ते सहस्रशः रूप्यकाणि प्राप्नुवन्ति। क्षम्यताम्, कथावाचने अपि इदानीं कियत् धनम् अस्ति इति वयं ज्ञातुं शक्नुमः। यत् अस्माकं छत्तीसगढ़े एकस्य कथावाचकस्य कथावाचनम् एतदर्थं न अभवत् यतोहि सः 31 लक्ष रूप्यकाणि स्वीकरोति। तु जनाः न दातुं शक्नुवन्ति, एतदर्थं तस्य कथावाचनम् अत्र न अभवत्। संपूर्ण जीवने अहं प्राध्यापिका भूत्वा अपि 31 लक्षस्य गृहनिर्माणम् अपि कर्तुं न शक्नोमि, तथा तेषाम् इदानीं आजीविकायाः अर्जनम् अस्ति। एकः ध्रुव इति संस्कृत बैंड अस्ति, तस्य संस्कृत बैंड इत्यस्य संगीतवृन्दः इत्यस्य यः निर्माता अस्ति तस्य नाम अस्ति डॉक्टर संजय द्विवेदी। सः मया सह सागर विश्वविद्यालये कार्यं कृतवान्।
सस्य ध्रुवा नाम्ना प्रथम संस्कृत बैंड इत्यस्य संस्कृत वृन्दस्य सह निर्माणं कृतवान्, यत्र तत्र संपूर्ण भारते तस्य कार्यक्रमाः इदानीं प्रचलन्ति, सः धनम् अर्जयति। वयम् उद्योगपतिः रूपेण अपि अनेके, इदानीम् अहं पुनीत गुप्ता महोदयस्य तु उदाहरणं दत्तवती एव। यदि वयं बाबा रामदेव विषये जानीमः चेत् ज्ञातुं शक्नुमः कि यत्किमपि अस्माकं शास्त्रेषु अस्ति तस्य एव उपयोगं कृत्वा इदानीं सः पतञ्जलि इत्यस्य निर्माणं कृत्वा धनस्य अर्जनं करोति। न केवलम् अर्जनं करोति, अपि तु भारतस्य प्रमुखेषु उद्योगपतिषु तस्य नाम अग्रगण्यः अस्ति। संस्कृत कविः रूपेण अपि इदानीं जनाः धन अर्जनं कर्तुं शक्नुवन्ति। शतशः अष्टावधानिनः सन्ति, येषां प्रतिभा इदानीं यथा प्रतिभा शतावधानिनः अष्टावधानिनः कविनः सन्ति, ये सहस्रशः कार्यक्रमेषु स्वस्य प्रतिभायाः प्रदर्शनं कृत्वा अपि धनमर्जयन्ति। केवलं प्रतिभा, तत्र प्रतिभायाः आवश्यकता वर्तते। इदानीं सोशल मीडिया इत्यस्य युगः वर्तते। संस्कृत चैनल्स भवन्ति। नित्यानंद मिश्रा महोदयस्य नाम सर्वे श्रुतवन्तः एव। तत्र यथा मिलियन फॉलोअर्स अन्ये ये यूट्यूब चैनल निर्माता सन्ति, तेषां तस्य यथा फॉलोअर्स सन्ति, तथैव ये संस्कृत चैनल्स इत्यस्य निर्माणं कृतवन्तः, तेषाम् अपि तथैव फॉलोअर्स भवन्ति। मिलियन ट्रिलियन फॉलोअर्स सन्ति, ततः अपि ते धनम् अर्जयन्ति। केवलं किम् अस्ति, एकस्मिन् पक्षे हिंदी इत्यस्य वर्णनम्, अन्यस्मिन् पक्षे संस्कृतस्य वर्णनं वा संस्कृतक्षेत्रे किं किं चलति ते इदानीं सम्यक्तया ज्ञात्वा संस्कृत चैनल्स निर्माणं कृत्वा अपि कार्यं कुर्वन्ति, धनम् अर्जयन्ति। यथा अन्ये सन्ति, ते बीकॉम पठित्वा आङ्ग्लभाषां पठित्वा यत्किमपि पठित्वा यथा ते कार्यं कुर्वन्ति, तथैव अस्माकं ये संस्कृतज्ञाः सन्ति ते अपि तथैव कार्यं कुर्वन्ति। सर्वे मदन मोहन झा महोदयस्य नाम श्रुतवन्तः एव। सः केन्द्रीय संस्कृत विश्वविद्यालयस्य परिसरे प्राध्यापकः अस्ति। मोबाइल एप्स निर्माता सः अस्ति। सः अनेके मोबाइल एप्स सः निर्माणं कृतवान्। इदानीं ये सीबीएसई पाठ्यक्रमे ये छात्राः सन्ति, तेषां मातुः मोबाइल मध्ये एप्स भवन्त्येव। धातुरूपावली, शब्दरूपावली, शब्दार्णवः, तत्र अनेके ये मोबाइल्स एप्स सन्ति, तेषामपि निर्माणम्। इदानीं किम् अस्ति कि केवलं संस्कृतज्ञानां कार्यं किं वयं न चिन्तयामः यत् वयं कर्मकाण्डं कृत्वा वयं केवलं तत् ज्योतिषं कृत्वा केवलं वयं कार्यं कर्तुं शक्नुमः। ये सॉफ्टवेयर इंजीनियर्स भवन्ति, ते अपि एप्स निर्माणं कुर्वन्ति। यदा वयं स्वस्य कंप्यूटर इत्यस्य अभ्यासं कृत्वा वयं कंप्यूटर इत्यस्य ज्ञानम् अर्जयित्वा कार्यं कुर्मः, तदा निश्चयेन अस्माकं कृते एकः इतोपि मार्गः अस्माकं कृते इदानीम् उपलब्धः भविष्यति इति तु निश्चितम् एव। संस्कृत ब्लॉग्स लेखकाः सन्ति, वेबसाइट्स निर्मातारः सन्ति, ते सर्वे इदानीम् अस्मिन् क्षेत्रे कार्यरताः सन्ति। पत्रिका संपादनस्य विषये अपि वयं जानीमः। वयं तु प्राध्यापकाः स्मः, जानीमः एव यत् इदानीं ये शोधपत्रिकाः सन्ति, तत्र तु सब्स्क्रिप्शन इति वयं स्वीकुर्मः चेत् तत्र रूप्यकाणि दातव्या एव। अनेके तथा सन्ति ये केवलं पत्रिका संपादनं कृत्वा एव, संस्कृतस्य पत्रिकाः एव संपादनं कृत्वा आजीविकायाः अर्जनं कुर्वन्ति इति अपि अस्ति। मोटिवेटर्स सन्ति। यः संस्कृतज्ञः अस्ति, सः सम्यक् मोटिवेटर सः एव भवितुं शक्यते, यतोहि नीतिशास्त्रं तु अस्माकम् एव शास्त्रम्। इदानीं ये मोटिवेटर्स सन्ति, ते अपि तथैव कार्यं कुर्वन्ति, ते अपि तथैव
इदानीं इदानीं ते अपि तथैव अग्रे अग्रे अस्माकं शास्त्रतः एव ज्ञानं स्वीकृत्य कार्यं कुर्वन्ति। इदानीं समयस्य न्यूनता अस्ति, अतः शासकीय अशासकीय क्षेत्रे आजीविकायाः अवसराः के सन्ति इदानीम् अहं वदामि, संक्षेपेण वदामि, यतोहि अत्र उदाहरणस्य आवश्यकता नास्ति एव। शालेय शिक्षणं तु अस्ति एव, शिक्षकाः वयं भवितुं शक्नुमः। सर्वे तु जानन्ति एव कि यदि वयं संस्कृतं पठामः चेत् शालेय शिक्षणं कर्तुं शक्नुमः। सर्वे वदन्ति अरे संस्कृत पढ़ के क्या बनोगे, अच्छा टीचर बनोगे, तो तस्मिन् विषये तु प्रश्नः एव नास्ति। उच्च शिक्षा मध्ये वयं प्राध्यापकाः भवितुं शक्नुमः, इतोपि वयं शोध सहायकाः अपि भवितुं शक्नुमः। अहम् उक्तवती इदानीं संस्कृतयुगं वर्तते। संस्कृतयुगम् इत्युक्ते अत्र अनेके तत्र अनेकानि संस्थानानि सन्ति, यथा संस्कृत प्रमोशन फाउंडेशन, संस्कृत संवर्धन संस्थानं, तत्र अनेके शोध सहायकाः सन्ति, ये तस्मिन् विषये शोधकार्यं कृत्वा पुस्तकानां निर्माणं कुर्वन्ति। तत्र टॉयज भवन्ति, तद् संस्कृत क्रीडनं कृते तत्र बालानां कृते भवन्ति। तो तस्य निर्माणं कथं करणीयम्, एतस्य कृते अपि उच्चशिक्षायां शोधसहायकानां नियुक्तिः भवति। यत्र कुत्रापि प्रोजेक्ट्स् भवन्ति, परियोजना कार्यं भवन्ति, तत्रापि प्रशासनिक सेवायां तु केवलम् एनी ग्रेजुएट, कोऽपि यदि स्नातकः भवति, संस्कृतेन स्नातकं सः कुर्यात् वा सः MBBS कुर्यात् वा सः बीटेक कुर्यात्, सः प्रशासनिक सेवायां गन्तुं शक्नोति। बिहार राज्ये डॉक्टर उमाशंकर ऋषि महोदयः वर्तते, तस्य शतशः छात्राः इदानीं प्रशासनिक सेवा मध्ये अस्ति। UPSC मध्ये अपि तस्य शतशः छात्राः सन्ति। केवलं संस्कृतं स्वीकृत्य एव ते सर्वे इदानीं प्रशासनिक सेवामपि कुर्वन्ति। ये संस्कृतज्ञाः सन्ति ते इतोपि सम्यक्तया प्रशासन मध्ये सफलाः भवितुं शक्नुवन्ति इति अपि जनाः मन्यन्ते। संस्कृतं स्वीकृत्य अपि प्रशासनिक सेवायां वयं गन्तुं शक्नुमः। भारतीय सेनायां धर्मगुरु इत्यस्मिन् पदे यः संस्कृतज्ञः अस्ति, संस्कृतस्य स्नातकः अस्ति, सः एव गन्तुं शक्नोति। अतः तत्र तु अस्माकं धर्मगुरु इत्यस्य पदे अस्माकम् एव अधिकारः वर्तते। संस्कृत संभाषण प्रशिक्षक रूपेण इदानीं आजीविकायाः अवसरः अस्ति। केन्द्रीय संस्कृत विश्वविद्यालयतः तु इदानीं 40,000 रूप्यकाणि दत्त्वा इदानीं मम राज्ये अपि रायपुरे एका भगिनी आगतवती। सा केन्द्रीय संस्कृत विश्वविद्यालयतः आजीविकां संस्कृत संभाषण प्रशिक्षिका रूपेण आजीविकां प्राप्य अत्र एकं प्रशिक्षण केन्द्रं चालयति। अनुवादकः ट्रांसलेटर इत्यस्य कृते हिंदी उत संस्कृतम उत आंग्ल भाषायां यः स्नातकः भवति, परास्नातकः भवति, सः अनुवादकः भवितुं शक्नोति। ट्रांसलेशन इत्यस्य कार्यम् इदानीं संसद भवने वा विधानसभायां भवति एव। अन्यस्मिन् ये अस्माकं कार्यालयाः सन्ति तत्रापि अनुवादकस्य कार्यं भवति। राजभाषा अधिकारिणः अपि सर्वेषु प्रान्तेषु नियुक्ताः सन्ति एव। इदानीं समाचार उद्घोषकः, वार्तावली कार्यक्रमः वयं पश्यामः, ये केपि तत्र समाचार उद्घोषकाः सन्ति ते केवलं संस्कृतं जानन्ति, संस्कृतं वदन्ति। यथा सामान्यतः एंकर्स भवन्ति तथैव समाचार उद्घोषकाः अपि भवन्ति। केवलं किन्तु अन्यत्र यदि वयं मीडिया मध्ये गच्छामः चेत् किं भवति कि तत्र समाचारे ये उद्घोषकाः सन्ति तत् बृहत् तस्य क्षेत्रं भवति, किन्तु अत्र यदि वयं संस्कृतं जानीमः चेत् समाचार उद्घोषकाः ते सर्वे इदानीं DU तः JNU तः PhD कुर्वन्ति, समाचार उद्घोषणं कुर्वन्ति। कम्प्यूटेशनल इदानीं वयं पश्यामः गूगल मध्ये ट्रांसलेशन भवति चेत् कोऽपि तु कृतवान् एव तत्र कार्यं गूगल मध्ये ट्रांसलेशन इत्यस्य, तु तत्रापि संस्कृतज्ञस्य आवश्यकता अस्ति एव।
तत्र सः कार्यं कृतवान्। एतदर्थम् इदानीं गूगल मध्ये वयम् अनुवादः प्राप्तुं शक्नुमः। इदानीं गिरीशनाथ झा महोदयः JNU मध्ये अस्ति, अम्बा कुलकर्णी महोदय हैदराबाद मध्ये विश्वविद्यालये पाठयति। ते सर्वे अस्मिन् क्षेत्रे कार्यरताः सन्ति। इदानीम् अहं निमेषद्वयं स्वीकृत्य अग्रे गच्छामः भगिनी। विविध पाठ्यक्रमाः कुत्र कुत्र किं किं चलन्ति एतस्मिन् विषये ज्ञानं बहु आवश्यकम् अस्ति। इदानीं यदि वयम् इच्छामः चेत् संस्कृतेन सह सेंट्रल संस्कृत यूनिवर्सिटी केंद्रीय संस्कृत विश्वविद्यालयतः BA ऑनर्स इन संस्कृत एंड सिविल सर्विसेज स्टडीज द्वादश कक्षा अनन्तरं मम एका परिचिता अस्ति। सा इदानीं लखनऊ परिसरे पठति। सा संस्कृतज्ञा न आसीत्। इदानीं सा द्वादशी कक्षा गणितमाध्यमेन उत्तीर्णं कृत्वा BA ऑनर्स इन संस्कृत एंड सिविल सर्विसेज स्टडीज। इदानीं वयं यदि प्रशासनिक सेवां गन्तुम् इच्छामः चेत् वयं तत्र पठितुं शक्नुमः। ITEP अर्थात् इंटीग्रेटेड टीचर एजुकेशन प्रोग्राम BA BEd इति वयं वदामः, तदपि वयं कर्तुं शक्नुमः। LLB ऑनर्स इन भारतीय ज्यूरिस्प्रुडेंस इत्युक्ते LLB इन संस्कृत, संस्कृत माध्यमेन वयं सेंट्रल संस्कृत यूनिवर्सिटी तः वयं पठितुं शक्नुमः। कंप्यूटर साइंस एंड नेचुरल लैंग्वेज प्रोसेसिंग, पोस्ट ग्रेजुएशन इन कंप्यूटर साइंस एंड नेचुरल लैंग्वेज प्रोसेसिंग इत्युक्ते संस्कृतेन सह कंप्यूटर अपि वयं पठितुं शक्नुमः। अनेके तत्र डिप्लोमा पाठ्यक्रमाः सन्ति। कर्मकांड, लाइब्रेरी इन्फॉर्मेशन, मैन्युस्क्रिप्ट, योगा, नेचुरोपैथी, यौगिक साइंस, वास्तु ज्योतिष, तत्र चाणक्य लीडरशिप एंड पॉलिटिकल स्किल्स अपि तत्र डिप्लोमा पाठ्यक्रमः अस्ति। धर्म एजुकेशन, इतोपि इंडियन क्लासिकल थिएटर इत्यस्य अपि सेंट्रल संस्कृत यूनिवर्सिटी तः डिप्लोमा पाठ्यक्रमाः चलन्ति। मैनेजमेंट सिस्टम मध्ये यथा वयं इदानीं MCA MBA कुर्मः तथैव डिप्लोमा इन इंडियन मैनेजमेंट सिस्टम, अर्थात प्राचीन काले कथं मैनेजमेंट सिस्टम अस्ति आधुनिक कालेन सह तस्य कथं तस्य समन्वयः भवति तत् सर्वं वयं तत्र पठितुं शक्नुमः। डिप्लोमा इन ट्रांसलेशन स्टडीज, यदि भवन्तः सेंट्रल संस्कृत यूनिवर्सिटी इत्यस्य वेबसाइट तत्र पश्यन्ति तत्र भवन्तः पठितुं शक्नुवन्ति यत् इदानीं केवलं संस्कृतं कर्मकाण्डस्य केवलं शिक्षकस्य कृते, प्राध्यापकस्य कृते, ज्योतिषाचार्यस्य कृते एव नास्ति। यदि भवन्तः सिविल सर्विसेज मध्ये गन्तुम् इच्छन्ति, यदि भवन्तः LLB कर्तुम् इच्छन्ति, यदि भवन्तः BA BEd कर्तुम् इच्छन्ति, यदि भवन्तः कंप्यूटर साइंस पठितुम् इच्छन्ति, तथापि भवन्तः संस्कृतं स्वीकृत्य पठितुं शक्नुवन्ति। अहं केवलम् अत्र संस्कृत केंद्रीय संस्कृत विश्वविद्यालयस्य एव उल्लेखं कृतवती। अनेकेषु विद्यालयेषु JNU अस्ति, DU अस्ति, तत्र स्किल डेवलपमेंट प्रोग्राम्स सर्वेषां कृते इदानीं सन्ति। अन्ये अपि ये इदानीं ये बहिर्तः अपि कर्तुम् इच्छन्ति तेषां कृते करस्पाण्डेन्स कोर्सेस् पत्राचार पाठ्यक्रमाः अपि प्रचलन्ति। अतः मित्राणि, संस्कृतस्य क्षेत्रे अनेके अवसराः सन्ति। केवलम् एतेषाम् अवसराणाम् उपयोगः वयं कर्तुं शक्नुमः न वा, वयं ज्ञातुं शक्नुमः न वा, अन्यान् वयं पाठितुं शक्नुमः न वा इति एव द्रष्टव्यम् अस्ति। किञ्चित् 5 निमेषाः अधिकाः अहं स्वीकृतवती, अतः क्षम्यताम्। भगिनी उक्तवती आसीत् यत् 25 निमेषाः एव वक्तव्या, किन्तु तत्र अनेके विषयाः आसन्, उदाहरणानि अपि आसन्। भवन्तः अत्र माम् आहूतवन्तः, मां श्रुतवन्तः। संस्कृत मातुः सेवायाः एषः अपि अवसरः आसीत्। मित्राणि, संस्कृतस्य युगं वर्तते। अस्माकम् इदानीं कार्यमस्ति यत् कुत्र कुत्र अस्माकं संस्कृतं गन्तुं शक्नोति इति वयं पठामः। संस्कृतं पठित्वा आधुनिकं भवामः इति। धन्यवादः। धन्यवादाः। संस्कृतं पठित्वा आधुनिकाः भवामः। उद्यमिता शासकीय क्षेत्रे अशासकीय क्षेत्रे इदानीं संस्कृतयुगः समागतः। महोदया बहु उत्तमरीत्या सर्वम् उक्तवती।
सादरं धन्यवादान् व्याहरामि। भवदीय मार्गदर्शनं वयं पाथेयरूपेण स्वीकृत्य कार्यं करिष्यामः। पुनः पुनः कोटिशः धन्यवादाः। इतः परं समागतेभ्यः धन्यताम् आविष्कर्तुं सम्भाषणयोजनायाः अस्याः प्रशिक्षिका सविता मौर्य महोदयां निवेदयामि यत् समागतेभ्यः धन्यवादज्ञापनं करोति इति सविता महोदया। अस्तु, धन्यवादाः सञ्चालक महोदयाय यत् मम कृते अवसरं दत्तवान् इति। सरस्वती मातुः एव अनुकम्पया अस्माकं बौद्धिकसत्रे अस्मिन् मुख्यवक्तृरूपेण समुपस्थिताः सन्ति। अस्माकं समक्षे संस्कृतमातुः वरदपुत्री दिव्या देशमुख महोदया, एतासां परं विदुषीणां राष्ट्रकल्याणाय सर्वदा तत्पराणां संस्कृतसमुपासिकानां महोदयानाम् अमृतोपम वचांसि श्रुत्वा वयं सर्वेपि आह्लादिताः धन्याश्च। एषा महोदया धर्म अर्थ काम मोक्षप्रदायिनी संस्कृतभाषायाम् आजीविकानाम् अवसराः कस्मिन् कस्मिन् क्षेत्रे भवितुं शक्नुवन्ति। प्रायशः सर्वेषु क्षेत्रेषु अनेकाः प्रकल्पाः दत्त्वा एषा महोदया अस्मान् सर्वान् बोधितवती सम्यक्तया। अतः महोदयानां कृते हृदयेन धन्यवादं व्यवहरामि, तथा च पुनः पुनः आगमनाय निवेदयामि यत् पुनः अग्रेपि यत् कदापि अवसरः भवति अस्माकं कृते भवत्याः सान्निध्यम् अवश्यमेव लब्धं भवेत् इति। धन्यवादाः पुनः पुनः महोदयायै। सम्प्रति येन प्रेरणया एताः कक्षाः सञ्चलन्ति अस्माकम् उत्तरप्रदेशसंस्कृतसंस्थानस्य निदेशकमहाभागाः, तेषाम् अपि धन्यवादं व्यवहरामि। संस्थानं द्वारा सञ्चाल्यमानाः अस्याः योजनायाः सर्वेक्षकाय भगवान् सिंह चौहान महोदयाय अपि धन्यवादं ज्ञापयामि। अस्माभिः सह ये अहर्निशं संलग्नाः भवन्ति, आवश्यकतानुसारं मध्ये मध्ये स्नेहेन अस्माकं कृते मार्गदर्शनं यच्छन्ति, प्रेरयन्ति च, तादृशः अस्माकं प्रशिक्षक समन्वयकाः अत्र उपस्थिताः सन्ति। धीरज मैथाणी महोदय, तेषामपि धन्यवादं करोमि। अत्र सह समन्वयकरूपेण अस्माकं सहयोगिने राधा भगिनी तथा च स्वागतभाषणं कृतवती दिव्यरञ्जन महोदयाय अपि धन्यवादं व्यवहरामि। अस्मिन् सत्रे सहयोगिरूपेण प्रतिभागं कुर्वती भगिनी या सम्यक्तया अतिथिपरिचयं कारितवती, लिङ्क् सञ्चालने अपि सन्नद्धा अस्ति, तस्यै आस्था शुक्ला भगिन्यै धन्यवादः। अस्य सत्रस्य यः सम्यक्तया अधुना सञ्चालनं कुर्वन् अस्ति रजनीश भ्राता, तस्य कृते अपि बहु बहु धन्यवादाः। अस्माकं बौद्धिकसत्रे प्रारम्भे वैदिकमङ्गलाचरणं कृतवान् सूरज अवस्थी महोदयः, सरस्वतीवन्दनां कृतवती आराध्या भगिनी, संस्थानगीतिका प्रस्तुतवती साइशा भगिनी, अतिथिपरिचयं तु कारितवती आस्था भगिनी, पुनः स्वागतगीतं गंगोत्री शुक्ला भगिनी सम्यक्तया कृतवती, स्वागतभाषणं पुनश्च अनुभवकथनं राहुल महोदय कृतवान्, संस्थानगीतिका मांडवी भगिनी, संस्कृतगीतम् एकं सुन्दरं प्रस्तुतवती मांडवी भगिनी, अनुभवकथनं च इतोपि एकं कृतवती रश्मि कोहली भगिनी। एतेषां सर्वेषां जनानां कृते ये मनसः हृदयेन अस्माकं बौद्धिकसत्रे स्वप्रतिभां प्रदर्शितवन्तः, तेषां कृते अपि बहुशः धन्यवादाः। सत्रस्य अन्ते अधुना शान्तिमन्त्रं करिष्यति, सूचनां च दास्यति सहयोगी गणेश द्विवेदी भ्राता, तस्मै अपि धन्यवादाः। एतस्य बौद्धिकसत्रस्य ये कारणभूताः भवन्ति अस्माकं मित्रप्रशिक्षकाः, ये
अस्मिन् सत्रे आगत्य सत्रस्य शोभाम् अवर्धन्त समुपासकानां कृते अपि अहं धन्यवादं करोमि। अपि च अत्र ये प्रत्यक्षरूपेण उपस्थिताः सन्ति, अप्रत्यक्षरूपेण समुपस्थिताः सन्ति, तेषां सर्वेषां कृते संस्कृत उपासकानां कृते अहं वारं वारं धन्यवादं करोमि। तथा च स्ववाणीम् अधुना विरमयामि। जयतु संस्कृतं, जयतु भारतम्। अधुना सत्रमिदं सञ्चालक महोदयाय समर्पयामि। सञ्चालक महोदय। धन्यवाद ज्ञापनं कृतवत्यै सविता भगिनी धन्यवादः। सत्रमिदं भवतां समागतानां समुपस्थित्या सहयोगेन च सम्पन्नं। तावत् शान्तिमन्त्राय अहं ऑनलाइन प्रतीक्षा गणेश दत्त द्विवेदी महोदयं निवेदयामि। धन्यवाद ज्ञापनं तथा च सूचनां ददातु इति गणेश दत्त द्विवेदी महोदय। धन्यवादाः। महोदयायाः कृत्वा वयं सर्वेपि प्रेरिताः औचिन्तिताः। दर्शनानां कृते पुनः एकवारं एकशः धन्यवादाः। नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृतवाणी। सदने सदने जन जन वदने जयतु चिरं कल्याणी। सत्यशील सौंदर्य समीरा ज्ञान जला गति सारा। कल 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 प्रवहति पावन संस्कृति धारा। पावन संस्कृति धारा। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग्। ओम शांति शांति शांति। धन्यवादाः। सूचनास्ति अद्यतन यत् लिङ्क् आसीत् तत् केवलं बौद्धिकशक्तिस्य एव आसीत्। यत् येन माध्यमेन भवन्तः प्रतिदिनं कक्षाम् आगच्छन्ति तद् लिङ्क् भवन्तः कक्षायाः भविष्यति। पुनः भवन्तः तस्य लिङ्क् माध्यमेन कक्षायां भविष्यन्ति। एषा लिङ्क् केवलं अद्यतन बौद्धिकशक्तिस्य एव आसीत्। अस्तु, धन्यवादाः। नमो नमः। शुभरात्रिः। धन्यवादः। नमो नमः। तेभ्यो सुमङ्गलरात्रिः। नमः। धन्यवादः। नमो नमः। नमो नमः महोदय। नमो नमः। शुभरात्रिः।